वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थल नित्यवासरसिकां तत्क्षान्ति संवर्धिनी। पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। शुकगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮ ಅತ್ಯಂತ ವೈಭವದಿಂದ ಪಾಂಚರಾತ್ರ ಆಗಮೋಕ್ತ ಪ್ರಕಾರವಾಗಿ ಅಮ್ಮನವರಿಗೆ ಈ ಕಾರ್ಯಕ್ರಮವನ್ನು ನೆರವೇರಿಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಭಕ್ತರೆಲ್ಲರ ಪರವಾಗಿ ಈ ಕಾರ್ಯಕ್ರಮ ಆಚರಿಸಲ್ಪಡ್ತಾ ಇರುವಂತಹದ್ದು. ಭಕ್ತರೆಲ್ಲರೂ ಕೂಡ ಬಹಳ ಭಕ್ತಿಯಿಂದ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ತಾ ಇದ್ದಾರೆ. ಅವರಿಂದ ಮೊಟ್ಟ ಮೊದಲಿಗೆ ಸಂಕಲ್ಪವನ್ನು ಮಾಡಿಸಿ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿದ್ದಾರೆ. ನಿರ್ವಿಘ್ನ ಪರಿಸಮಾಪ್ತಿಗಾಗಿ ವಿನಾಯಕನ ಪೂಜೆಯ ಪರ್ಯಾಯವಾಗಿ ವಿಶ್ವಕ್ಸೇನನ ಆರಾಧನೆಯನ್ನು ಮಾಡಿ ಕಾರ್ಯಕ್ರಮವನ್ನು ಆರಂಭಿಸಿರುವಂತಹದ್ದು. ಅತ್ಯಂತ ಭಕ್ತಿಯಿಂದ ಶ್ರದ್ಧೆಯಿಂದ ಜಗನ್ಮಾತೆಯಾದಂತಹ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರನ್ನು ಸ್ಮರಿಸುತ್ತಾ ಶ್ರೀನಿವಾಸ ದೇವರನ್ನು ಕೂಡ ಸ್ಮರಿಸುತ್ತಾ ಭಕ್ತರಾದ ನಾವೆಲ್ಲರೂ ಕೂಡ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳೋಣ. ಅತ್ಯಂತ ಶ್ರೇಷ್ಠವಾಗಿರ್ತಕ್ಕಂತಹ ಈ ಕಾರ್ಯಕ್ರಮ ಸ್ಥಳ ಶುದ್ಧಿ, ವಾತಾವರಣ ಶುದ್ಧಿ, ದ್ರವ್ಯ ಶುದ್ಧಿ, ಆತ್ಮಶುದ್ಧಿಗಾಗಿ ನಡೆಸುವಂತಹ ಶುದ್ಧಿ ಪುಣ್ಯಾಹ ವಾಚನದಿಂದ ಕಾರ್ಯಕ್ರಮ ಆರಂಭವಾಗ್ತಾ ಇದೆ. ಅದಾದ ನಂತರ ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣ ಧಾರಣೆ, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೂ ಕೂಡ ಕಂಕಣವನ್ನು ಕಟ್ಟುತ್ತಾರೆ. ತದನಂತರ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತದ ಸಮರ್ಪಣೆಯನ್ನು ಮಾಡಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನೆರವೇರಿಸಿಕೊಡುವಂತಹದ್ದು. ದೇವೈರ್ ಸಮಾಭೃತಾಃ ಪಾವಮಾನಿ ಸ್ವಸ್ತ್ಯಯನೀಃ ಸುದುಘಾಹಿ ಘೃತಶ್ರುತಃ ಋಷಿಭಿಃ ಸಂಭೃತೋ ರಸಃ ಬ್ರಾಹ್ಮಣೇಷ್ವಮೃತಗಂ ಹಿತಂ ಯೇನ ದೇವಾಃ ಪವಿತ್ರೇಣ ಆತ್ಮಾನಂ ಪುನತೆ ಸದಾ. ತೇನ ಸಹಸ್ರಧಾರೇಣ ಪಾವಮಾನ್ಯಃ ಪುನಂತು ಮಾ ಪ್ರಾಜಾಪತ್ಯಂ ಪವಿತ್ರಂ ಶತೋದ್ಯಾಮಗಂ ಹಿರಣ್ಮಯಂ ತೇನ ಬ್ರಹ್ಮವಿದೋ ವಯಂ ಭೂತಂ ಬ್ರಹ್ಮ ಪುಣೀಮಹೇ. ಇಂದ್ರಃ ಸುನೀತಿ ಸಹ ಮಾ ಪುನಾತು ಸೋಮಃ ವರುಣಃ ಸಮೀಚ್ಯ ಯಮೋ ರಾಜಾ ಅಪ್ರಮೃಣಾಭಿಃ ಪುನಾತು ಮಾ ಜಾತವೇದಾಮೋರ್ಜಯಂತ್ಯಾ ಪುನಾತು ಭೂರ್ಭುವಃ ಸುವಃ ತಚ್ಛಂಯೋರಾವೃಣೀಮಹೇ. ಗಾತುಂ ಯಜ್ಞಾಯ ಗಾತುಂ ಯಜ್ಞಪತಯೇ ದೈವೀ ಸ್ವಸ್ತಿರಸ್ತು ನಃ ಸ್ವಸ್ತಿರ್ಮಾನುಷೇಭ್ಯಃ ಊರ್ಧ್ವಂ ಜಿಗಾತು ಭೇಷಜಂ ಶನ್ನೋ ಅಸ್ತು ದ್ವಿಪದೇ ಶಂಚತುಷ್ಪದೇ. ಓಂ ಶಾಂತಿ ಶಾಂತಿ ಶಾಂತಿ. ಓಂ. श्रीगुरुभ्यो नमः। हरिः ॐ। छन्दागुंसि उपेति दधाति पशवः वै छन्दागुंसि पशून् एव अवेति रुन्धे छन्दागुंसि वै देवानां वामं पशवः वामम् एव पशून् अवेति रुन्धे एतां ह वै यज्ञसेन इति यज्ञासेनः चैत्र्यायनः चितिं विदां चकारातया वै सः पशून् अवेति अरुन्धायत् एताम् उपदधातीत्युपदधाति पशून् एव अवेति रुन्धे। गायत्रीः पुरस्तात् उपेति दधाति तेजः वै गायत्री तेजः एव मुखतः धत्ते। मूर्धन्वतीरिति मूर्धन्वतीः भवन्ति। मूर्धानम् एव एनं समानानां करोति त्रिष्टुभः उपेति दधाति। इन्द्रियं वै त्रिष्टुक् इन्द्रियम् एव मध्यतः धत्ते। जगतीः उपेति दधाति जागताः वै पशवः पशून् एव अवेति रुन्धे। अनुष्टुभ इत्यनुष्टुभः उपदधातीत्युपादधाति। प्राणा इति प्राणाः वै अनुष्टुभित्यनुस्तुप् प्राणानामिति प्राणानाम् उत्सृष्ट्या इत्युत सृष्ट्यै। बृहतीः उष्णिः आह पङ्क्तीः अक्षरपङ्क्तिरित्यक्षरपङ्क्तिः इति विषुरूपाणीति विषुरूपाणि। छन्दागुंसि उपेति दधाति विषुरूपा इति विषुरूपाः वै पशवः पशवः। छन्दागुंसि विषुरूपाणिति विषुरूपान् एव पशून् अवेति रुन्धे। विषुरूपमिति विषुरूपम् अस्य गृहे दृश्यते यस्य एताः उपधीयन्त इत्युपाधीयन्ते यः ऊच एनाः एवं वेद अतिछन्दसमित्यति छन्दसम् उपेति दधाति अतिछन्दा इत्यति छन्दाः वै सर्वाणि छन्दागुंसि सर्वेभिः एव एनं छन्दोभिरिति छन्दःभिः चिनुते। वर्ष्मा वै एषा छन्दसां यत् अतिछन्दा इत्यति छन्दाः यत् अतिछन्दसमित्यति छन्दसम् उपदधातीत्युपादधाति। वर्ष्मा एव एनं समानानां करोति द्विपदा इति द्विपदा आह उपेति दधाति द्विपादिति द्विपात् यजमानः प्रतिष्ठित्या इति प्रतिस्थित्यै। सर्वाभ्यः वै देवताभ्यः अग्निः चीयते यत् सयुज इति सायुजः न उपदध्यादित्युपदध्यात्। देवता आह अस्य अग्निं वृञ्जीरन् यत् सयुज इति सायुजः उपदधातीत्युपादधाति। आत्मना एव एनं सयुजमिति सायुजं चिनुते न अग्निना वीतिरुध्यते अथो इति यथा पुरुषः स्नावभिरिति स्नावभिः सन्तत इति सन्ततः एवम् एव एताभिः अग्निः सन्तत इति सन्ततः अग्निना वै देवाः सुवर्गमिति सुवहागं लोकम् आयन् ताः अमूः कृत्तिकाः अभवन् यस्य एताः उपधीयन्त इत्युपधीयन्ते सुवर्गमिति सुवहागम् एव लोकम् एति गच्छति प्रकाशमिति प्रकाशं चित्रम् एव भवति मण्डलेष्टका इति मण्डला इष्टकाः उपेति दधाति इमे वै लोकाः मण्डलेष्टका इति मण्डला इष्टकाः इमे खलु वै लोकाः देवपुरा इति देवपुराः देवपुरा इति देवपुराः एव प्रेति विशति न आर्तिम् एति ऋच्छति अग्निं चिक्याणः विश्वज्योतिष इति विश्वज्योतिषः उपेति दधाति इमान् एव एताभिः लोकान् ज्योतिष्मतः कुरुते अथो इति प्राणानिति प्राणान् एव एताः यजमानस्यादाध्रति एताः वै देवताः सुवर्ग्या इति सुवहाग्याः ताः एव अन्वारभ्येत्यनु आरभ्य सुवर्गमिति सुवहागं लोकम् एति वृष्टिसनीरिति वृष्टिसनीः उपेति दधाति वृष्टिम् एव अवेति रुन्धे। यत् एकधेत्येकाधा उपदध्यादित्युपदध्यात् एकं ऋतुं वर्षेत् अनुपरिहारमित्यनुपरिहारं साधयति। इमान् लोकान् समिति याति प्लवः वै एषः अग्नेः यत् संयानीरिति संयानीः यत् संयानीरिति संयानीः उपदधातीत्युपदधाति प्लवम् एव एतम् अग्नये उपेति दधाति उत यस्य एतासु उपहितास्वित्युपहितासु आपः अग्निं हरन्ति अहृतः एव अस्य अग्निः आदित्येष्टका इत्यादित्या इष्टकाः उपेति दधाति आदित्याः वै एतं भूत्यै प्रतीति नुदन्ते यः अलं भूत्यै सन् भूतिं न प्राप्नोतीति प्राप्नोति आदित्याः एव एनं भूतिं गमयन्ति अथौ असौ वै एतस्य आदित्यः रुचम् एति दत्ते यः अग्निं छित्त्वा न रोचते यत् आदित्येष्टका इत्यादित्या इष्टकाः उपदधातीत्युपदधाति असौ एव अस्मिन् आदित्यः रुचं दधाति यथा असौ देवानां रोचते एवम् एषः एव एषः मनुष्याणां रोचते। घृतेष्टका इति घृत इष्टकाः उपेति दधाति एतत् वै अग्नेः प्रियं धाम यत् घृतम् प्रियेण एव एनं धाम्ना समिति अर्धयति अथो इति तेजसा अनुपरिहारमित्यनुपरिहारं साधयति अपरिवर्गमित्यपरिवर्गम् एव अस्मिन् तेजः दधाति प्रजापतिरिति प्रजापतिः अग्निम् अचिनुता सह यशसा वीति आर्ध्यता सह एताः यशोदा इति यशः दाः अपश्यत् ताः उपेति अधत्ता ताभिः वै सह यशः आत्मन् अधत्ता यत् यशोदा इति यशः दाः उपदधातीत्युपदधाति यशः एव ताभिः यजमानः आत्मन् धत्ते पञ्च उपेति दधाति पाङ्क्तः पुरुषः यावान् एव पुरुषः तस्मिन् यशः दधाति। देवासुरा इति देवा असुराः संयत्ता इति संयत्ताः आसन् कनीयागं सह देवाः आसन् भूयागं सह असुराः ते देवाः एताः इष्टकाः अपश्यन् ताः उपेति अदधत भूयस्कृदिति भूयः कृत् असि इति एव भूयागं सह अभवन् वनस्पतिभिरिति वनस्पतिभिः ओषधिभिरित्योषधिभिः वरिवस्कृदिति वरिवः कृत् असि इति इमाम् अजयन् प्राची असि इति प्राचीं दिशम् अजयन् ऊर्ध्वा असि इति अजयन् अन्तरिक्षसदित्यन्तरिक्षासत् असि अन्तरिक्षे। अदृश्रमस्य केतवो विरश्मयो जनाः अणु भ्राजन्तो अग्नयो यथा वयामगृहेतोऽसि सूर्याय त्वा भ्राजयते यो न सूर्याय त्वा भ्राजे सूर्यभ्राजस्वं भ्राजस्वाग्नस्त्वं देवेष्वसे भ्राजस्वानहं मानुष्येषु भूयासम्। उदुत्यं जातवेदसं देवं वाहं केतवः। दृशे विश्वाय सूर्यम् उपयामगृहेतोऽसि सूर्याय त्वा भ्राजयेष ते योनिः सूर्याय त्वा भ्राजे सूर्यभ्राजस्वं भ्राजस्वाग्नस्त्वं देवेष्वसे भ्राजस्वानहं मानुष्येषु भूयासम् चित्रं देवानामुदागादने गञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्यवा पृथिवे अन्तरिक्षज्ञसूर्य आत्मा जगदस्तस्तुषश्च। उपयामगृहेतोऽसि सूर्याय त्वा भ्राज एष ते योनिः सूर्याय त्वा भ्राजे सूर्यभ्राजस्वं भ्राजस्वाग्नस्त्वं देवेष्वसे भ्राजस्वानहं मानुष्येषु भूयासम्। विना इन्द्रमृधो जहिनी च यच्छ पृतन्यतः यो अस्माँ अभिदा सत्यधरङ्गमयतमाः उपयामगृहेतोऽसेन्द्राय त्वा विमृध एष ते योनिरिन्द्राय त्वा विमृधे वाचस्पतिं विश्वकर्माणमूतये मनोजुवं वाजे अद्याहुवेमा स नो विश्वानि हवानानि जोषद्विश्वशम्भुरवसे साधुकर्मा। उपयामगृहेतोऽसेन्द्राय त्वा विश्वकर्मण एष ते योनिरिन्द्राय त्वा विश्वकर्मणे विश्वकर्मन् हविषा वावृधान स्वयं यजस्व पृथिवे मुतद्याम् मुह्यं वन्ये अभितः सपत्ना इहास्माकं मघवा सूरिरस्तु। उपयामगृहेतोऽसेन्द्राय त्वा विश्वकर्मण एष ते योनिरिन्द्राय त्वा विश्वकर्मणे विश्वकर्मन् हविषा वर्धनेन त्रातारमिन्द्रमकर्णोरयुध्यम् तस्मै विषः समानमन्तपूर्वेरयमुग्रो विहव्यो यथा सत्। उपयामगृहेतोऽसेन्द्राय त्वा विश्वकर्मण एष ते योनिरिन्द्राय त्वा विश्वकर्मणे उपयामगृहेतोऽस्यग्नये त्वा गायत्रच्छन्दसं गृह्णामीन्द्राय त्वा तृष्टुप्छन्दसं गृह्णामि। विश्वेभ्यस्त्वा देवेभ्यो जगच्छन्दसं गृह्णाम्यनुष्टुप्तेभिगरः वृषेणां त्वा पद्मन्नाधो नौमि कुकोणनानां त्वा पद्मन्नाधो नौमि बन्धनानां त्वा पद्मन्नाधो नौमि मध्वं दमानां त्वा पद्मन्नाधो नौमि शुक्रं त्वा शुक्र आधो नौम्यह्नारोपे सूर्यस्य रश्मिषु काकोहज्ञरूपं वृषभस्य रोचते बृहत्सोमः सोमस्य पुरोग शुक्र शुक्रस्य पुरोगाः यत्ते सोमादाभ्यन्नाम जागृवे तस्मै त्वा गृह्णामि तस्मै ते सोम सोमाय स्वाहा। उसिक्त्वं देव सोमाग्ने प्रियं बाध्वपेः वसे त्वं देव सोमेन्द्रस्य। प्रियं बाधोऽपि अस्मत्साघात्वं देव सोम विश्वेषां देवानां प्रियं बाधोऽपि। प्राणाय मे वर्चोदा वर्चसे पवस्व व्यानाय मे वर्चोदा वर्चसे पवस्व उदानाय मे वर्चोदा वर्चसे पवस्व वाचे मे वर्चोदा वर्चसे पवस्व क्रतो दक्षाभ्यां मे वर्चोदा वर्चसे पवस्व श्रोत्राय मे वर्चोदा वर्चसे पवस्व चक्षुर्भ्यां मे वर्चोदसौ वर्चसे पवेधाम् आत्मने मे वर्चोदा वर्चसे पवस्वौजसे मे वर्चोदा वर्चसे पवस्वायुषे मे वर्चोदा वर्चसे पवस्व विश्वाभ्यो मे प्रजाभ्यो वर्चोदसौ वर्चसे पवेधाम्। कोऽसि कतमोऽसि कस्यासि को नामासि यस्य ते नामामन्मह्यं त्वा सोमेनाते द्रपामां भोर्भुवस्वस्व प्रजा प्रजया भूयासं सुवीरो वीरे सुपोषः पोषेः उदत्यञ्जातवेदसं देवं वाहन्ति केतवः दृशे विश्वाय सूर्यं चित्रं देवानामुदगादनेः कञ्चक्षुर्मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवे अन्तरिक्षज्ञसूर्य आत्मा जगतस्तस्तुषश्च अग्निनय स्वपथाराय अस्मान् विश्वानि देववयुनानि विद्वान् योऽभ्यस्मज्जोहराणमेनो भूयिष्ठान्त नाम उक्तिं विधेमाम् अयन्नाः अग्निर्वरेव शृणोत्वयं रथः पुरयेत प्रभिन्दन् अयं वाजाञ्जयतु वाजसाता अयज्ञशत्रूञ्जयतु जर्हृषाणः स्वाहा। रूपेण वो रूपमभ्यागां तुथो वो विश्ववेद विभजतु। विश्ववेद विभजतु। इन्द्रमृदो जगिनी च व्रतन्यतः तो अस्मां आभिदा सत्यदरङ्गमयातमाः रूपेण वो रूपमभ्यागाहं दुथो वो विश्ववेदा विभजतु स प्रजा सोमगोपाः समास्त्वाग्नवर् समुद्रं गच्छ स्वाहा देवज्ञ सवितारं गच्छ स्वाहा अंतरिक्षं गच्छ स्वाहा मित्रावरुणो गच्छ स्वाहा होरात्रे गच्छ स्वाहा छन्दाग्नसि गच्छ स्वाहा। या वा पृथिवे गच्छ स्वाहा सोमं गच्छ स्वाहा यज्ञं गच्छ स्वाहा नभो दिव्यं गच्छ स्वाहा अग्निं वैश्वानरं गच्छ स्वाहा मनो मेहार्यच्छ दिवं धूमो गच्छ त्वं परीक्षं ज्योतिः पृथिवीं भस्मना प्रण स्वाहा मा भो मौषधेर्षज्ञसेर्धाम्नो धाम्नो राजज्ञस्ततो वरुणनो मुञ्च यदाहुरग्न्या इति वरुणे दिशपामहे ततो वरुणनो मुञ्च। कोऽसि कतमोऽसि कस्यासि को नामासि यस्यात् नाम मन्मह्यं त्वा सोमेन दृपामा भूर्भुवः स्वः प्रजा प्रजया भूयासं सुवीरोः वीरे स्वपोषः पोषैः ओदुत्यञ्जातवेदसं देवं वहन्ति केतवाः दृश विश्वाय सूर्यम् चित्रं देवानामुदगादने गञ्चक्षोः मित्रस्य वरुणस्याग्नेः आप्राद्या वा पृथिवे अन्तरिक्षज्ञ सूर्य आत्मा जगतस्तस्तुषश्च अग्नया सुपथा राये अस्मान् विश्वानि देववयुनानि विद्वान् योऽस्मज्जोरानमेनो भूयिष्ठान्ते नमा उक्तिं विधेम अयं नोः अग्निर्वरे वस्कृणो त्वयं रथः पुरयेतु प्रभिन्दन् अयं वाजां जयतु वाजसाता अयज्ञशत्रून् जयतु जर्हृषाणः स्वाहा रूपेण वो रूपमभ्यागां तुथो वो विश्ववेदा विभजतु यो मह्यं हृदिग्रहेन्द्रे रुद्राय त्वा मह्यं वरुणो ददातु स्वाहामृतत्वमस्यात् प्राणो दात्रये धीमयो मह्यं प्रतिग्रहेत्रे बृहस्पतये त्वा मह्यं वरुणो ददातु स्वाहामृतत्वमस्यात् त्वद्दात्रये धीमयो मह्यं प्रतिग्रहेत्रे यमाय त्वा मह्यं वरुणो ददातु सोऽमृतत्वमस्यात् तयो दात्रये धीमयो मह्यं प्रतिग्रहेत्रे को दात् कस्मादात् कामो दात् कामाय दात् कामो दाता कामः प्रतिग्रहेता कामे तत्ते तव कामशता भो न जामहे समिन्द्रनो मनसा निगोभिः सज्ञसुरभिर्मघवन् सज्ञस्वस्त्या सम्ब्रह्मणा देवकृतं यदस्य संदेवानाग् सुमतो यज्ञयानां संवत्ससा पयसा सन्तनोभिरगन्महिमना सा सज्ञशिवेन त्वष्टा सुदत्र विदधातुरायो नो मारुष्टुतन्वो यद्विलिष्टम् धातारातिः सवितदञ्जोषन्तां प्रजापधर्मधिपादेवो अग्निः त्वष्टा विष्णुः प्रजया सज्ञरराणो यजमानाय द्रवेणं दधातु सुगावो देवाः सदा न अकर्मय अजग्मदग्न सवनञ्जुषाणाः धरमाणा वहमाना हवेज्ञस्मे दत्तवसवो वसोनि याम् आवाह उषतो देवदेवाग्स्तान् प्रेरायस्वे अग्ने सधस्थे। पतिवाग्सश्च विश्वेशं घर्मज्ञस्वरातिष्ठदानो वयज्ञे हित्वा प्रयति यज्ञे अस्मिन्नग्ने होतारमवृणीमहेह रथगया रथगुता समिष्टा प्रजानन्यज्ञमुपायाहि विद्वान् देवाः गातुविदो गातुमित्वा गातुमितान् मनसस्पद इमं देवयज्ञज्ञ स्वाहा पादेधाः। यज्ञं यज्ञं गच्छ यज्ञपातिं गच्छ स्वां योनिं गच्छ स्वाहा। एष ते यज्ञो यज्ञपते सहसोक्तवाकः सर्ववीरस्तञ्जोषस्व स्वाहा। वरुणश्चकारसौर्याय पन्थामन्वे तव ओ अपदे पाद प्रतिदातवे करुतापवक्ता हृदया विदश्चित्। नमो वरुणायाभिष्टेतो वरुणस्य पाशाः अग्नेरणे गमप आविवेशापान्नपात् प्रतिरक्षन्न सूर्यम्। दमे दमे समिधैः यक्षग्ने प्रतेद जिह्वा घृतमुच्चारण्यत् स्वाहा। समुद्रे ते हृदयमप्स्वन्तः सन्त्वाभिसन्तोषधीरुतापाः स्वमेत्रिया न आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु। तस्मान् वेष्टियं च वयं विष्मः। इदमापः प्रवाहत यत्किञ्च दुरितं मयि यद्वाहमपि दुद्रोह यद्वा क्षेप उतानृतम्। ऋग्हि राजा वरुणश्चकारसौर्याय पन्थामन्वे तव अपदे पादा प्रतिदातवे करुतापवक्ता हृदया विधश्चित्। नमो वरुणायाभिष्टेतो वरुणस्य पाशाः अग्नेरणे गमप आविवेशापान्नपात् प्रतिरक्षन्न सूर्यम्। दमे दमे समिधैः यक्षग्ने प्रतित जिह्वा घृतमुच्चारण्यत् स्वाहा। समुद्रे ते हृदयमुप्स्वन्तः सन्त्वाभिसन्तोषधीरुतापाः स्वमेत्रिया न आप ओषधयः सन्तु दुर्मेत्रियास्तस्मै सन्तु। ओस्मान् वेष्टियं च वयं विष्मः। इदमापप्रवाहत यत्किञ्च दुरितं मयि यद्वाहमापि दुद्रोह यद्वा क्षेपौतानृतम्। हविष्मादेरिमा आपो हविष्माम् आविवासते हविष्माहं देवा अध्वरो हविष्माहम् अस्तु सूर्याः। अग्नेर्वोपन्नगृहस्य सदासि साधयामि। इन्द्राग्न्योर्भागधेये स्थमित्रावरुणयोर्भागधेये स्था। अमोर्या उपसौर्येयाभिर्वासौर्यः सह तानो हिन्वन्तध्वरम्। हृदे त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा। ऊर्ध्वा द्वारं दिवि देवेषु होत्रा यच्छा सोमाराजन् विश्वास्त्वं प्रजा उपावरोह विश्वास्त्वां प्रजा उपावरोहन्तु शृणोत्वग्निसमिदाहवं मे शृण्वन्तापो दिशनाच्च देवेः त्वताग्रावाणो विदुषो न यज्ञज्ञ शृणोतु देवः सविताहवं मे स्वाहा। देवेरापो अपान्मपाद्यो वा ऊर्मिर्हविष्यः इन्द्रिया वा अन्मदिन्दमः तं देवेभ्यो देवत्रा दादशुक्रपेभ्यः येषां भागस्थ स्वाहा। कार्षेरसि समुद्रस्य त्वाक्षत्या उन्नयामि समापो अद्भिरद्मदसमोषधिभिरोषधीः यमग्न पृत्स्वमत्यमपावाजेषु यञ्जुनाः शयन्ता शश्वतेरिष स्वाहा। उरग्नेः राजा वरुणश्चकारसूर्याय पन्थामन्वे तव अपदे पादा प्रतेधातवे करुतापवक्ता हृदया विधश्चित्। नमो वरुणायाभिष्टेतो वरुणस्य पाशः अग्नेरनेकमप आविवेशापान्नपात् प्रतिरक्षन्न सूर्यम्। दमे दमे समिधैः यक्षाग्ने प्रतेते जिह्वा घृतमुच्चारण्यत् स्वाहा। समुद्रे ते हृदयमप्स्वन्तः सन्त्वाविसन्तोषधिरुतापाः। यज्ञस्य त्वा यज्ञपते सोक्तोक्तोः नमो वाके वेधेम यत्स्वाहा। देवीराप एष वो गर्भस्तग्न सुप्रेतग्न सुभृतं बिभृता। देवासो महिषते लोकः परे च वक्षि सञ्च वक्षे। अवाभृथनि चुम्बुनि चेरुरासि निचुम्पुनाम् अवदेवैर्देवकृतमेनो यासि शमवमर्त्यैर्मर्त्याकृतं पुरुराव्णोः देवर्षस्पाहि। देवानाज्ञसमिदसे यजदुदशमास्य गर्भो जरायो न सः। यथायं वायुरेजति यथा समुद्र एजत्येवायं दशमास्य अस्रज्जरायो न सः। यस्यास्ते यज्ञियो गर्भो यस्यायो निर्हिरण्ययी अङ्गान्यह्रोता यस्य सम्मात्रा समाजे गमज्ञस्वाहा। पुरुधस्मो विश्वरूप इन्दोरन्तर्महिमानमानं च धीराः। एकापदेन द्विपदेन त्रिपदेन चतुष्पदे अष्टापदे भुवनानुप्रथन्ताज्ञस्वाहा। मरुतो यस्य क्षये पथा दिवो विमहसः ससो गोपातमो जनाः। महेन्द्यो पृथिवी च मयि यज्ञं मे मिक्षतां विप्रतान्नो भरेमभिः। आजघ्रकलशं मह्या त्वा विशन्दिन्दवः। पुनरोर्जा निवर्तस्वसानः सहस्रं धुक्षोरुधार पयस्वते पुनर्मावेशताद्रयिः। हव्यकाम्य इलरन्द चन्द्र ज्योतिर्दित सरस्वति महि विश्रुते एताते अग्न्ये नामानि देवेषु मा सुकृतं ब्रूतात्। इह रतेरिह मध्वमिह धृतेरिह स्वधृति स्वाहा। उपसृजं धरुणं मातृधरुणो मातरं धयं रायस्पोषमस्मासु देधरत् स्वाहा। अगन्मज्योतिरमृता अभोमदिवं पृथिव्या अध्यारोहामा अवेदाम देवान् स्वर्ज्योतेः युवन्द्रमिन्द्रा पर्वता पुरो युधायो न पृतन्यादपतन्तमिद्धातं वज्रेण तन्तमिद्धातं दूरे चत्तायच्छं सद्गहण यदि नक्षदस्माकज्ञशत्रुं परेशोरविश्वतो धर्मादहर्षेष्टविश्वतः। भूर्भुवस्वस्व प्रजा प्रजया भूयासं सुवीरो वीरे सुपोषः पोषैः। परमेष्ट्यभिधेत प्रजापतिर्वाचो व्याहृतायामन्दो अच्छेतः सविता संज्ञाम् विश्वकर्मा दीक्षायां पूषासो मत्क्रयण्याम् इन्द्रश्च मरुतश्च क्रयायोपाधितः असुरपण्यमानो मित्रक्रेतः विष्णुशिपिविष्ट ओरा आसन्न विष्णोर्नरन्धेश प्रोह्यमानः सोम आगतो वरुण आसन्द्यामासन्नः अग्निराग्नेन्द्र इन्द्रोह व्यर्थाने अथर्वोपावह्रियमाणो विश्वे देवा अज्ञसुषुण्युप्यमानेषु विष्णोराप्रेतपा अप्यायमानो यमसो यमानो विष्णुः सम्भ्रियमाणः वायुः पूयमानः शुक्रः पूतः शुक्रक्षेरश्रेर्मन्थे सक्तुश्रेः विश्वे देवाश्चमशेषोन्नेतोषुर्होमायोद्यतः रुद्रो हूयमानो वातोऽभ्यावृत्तो नृचक्ष प्रतिख्यातो भक्षपेत पितरो। वसेयायुत्सम्भोसम्भूतं चित्रकेतप्रभानाभान् सम्भान् ज्योतिष्माग्नस्तेजस्वानाथमग्नस्तपन्नमितपन् रोचनो रोचमान शोभन शोभमान कल्याणः। Shri Venkatapati Alamelu మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. परेते असुराः यस्य एताः उपधीयन्त इत्युपधीयन्ते भूयान् एव भवति। अभीति इमान् लोकान् जयति भवति आत्मना अपरेति अस्य भ्रातृव्यः भवति। अप्सुषदित्यप्सु सत् असि श्येनसदिति श्येन सत् असि इति आह। एतत् वै अग्नेः रूपं रूपेण एव अग्निम् अवेति रुन्धे पृथिव्याः त्वा द्रविणे सादयामि इति आह। इमान् एव एताभिः लोकान् द्रविणावत इति द्रविणावतः कुरुते आयुष्याः उपेति दधाति आयुः एव अस्मिन् दधाति अग्ने यत् ते परं हृत् नाम इति आह। एतत् वै अग्नेः प्रियं धाम प्रियम् एव अस्य धाम उपेति आप्नोति तौ एति इहि समितिरभावहै इति आह। वीति एव एनेन परीति धत्ते पाञ्चजन्येष्विति पाञ्चजन्येषु अपीति एधि अग्ने इति आह। एषः वै अग्निः पाञ्चजन्य इति पाञ्चजन्यः। यः पञ्चचितीक इति पञ्चचितीकः तस्मात् एवम् आह ऋतव्या आह उपेति दधाति। एतत् वै ऋतूनां प्रियं धाम यत् ऋतव्या आह ऋतूनाम् एव प्रियं धाम अवेति रुन्धे सुमेक इति सुमेकः इति आह। संवत्सर इति संवत्सरः वै सुमेक इति सुमेकः संवत्सरस्येति संवत्सरस्य एव प्रियं धाम उपेति आप्नोति। प्रजापतेरिति प्रजापतेः अक्षि अश्वयत् तत् परेति अपतत् तत् अश्वः अभवत् यत् अश्वयत् तत् अश्वस्य अश्वत्वमित्यश्वत्वं तत् देवाः अश्वमेधेनेत्यश्वमेधेन एव प्रतीति अदधुः। एषः वै प्रजापतिमिति प्रजापतिं सर्वं करोति यः अश्वमेधेनेत्यश्वमेधेन यजते सर्वः एव भवति। सर्वस्य वै एषा प्रायश्चित्तिः यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्त वै शीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमान् जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति। अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। स्वाहा। వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ ఈ పచ్చల కడియాల పణతి చలంగ వచ్చెను అలమేలు మంగ వచ్చెను అలమేలు మంగ. బంగారు చేది విడీలు పూని బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా బంగారు చేది విడీలు పూని శృంగారవతులు వేవేలో రాగా రంగైన విల్జామరలు వీవ రంగైన విల్జామరలు. సొంపగు జవరాలు మాంగళ్యలీల సొంపగు జవరాలు వచ్చెను అలమేలు మంగా ఈ పచ్చల కడియాల పణతి చలంగా వచ్చెను అలమేలు మంగా. పలుకుల తేనియలోలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా పలుకుల తేనియలోలుకా చెంత చిలుకలు కలకల పలుకా రవల గెలుపు పావలు ముద్దుగులుక మీటి కలికి చూపుల మొనలు తడుకని చిలుక వచ్చెను అలమేలు మంగా రవల గెలుపు.